फलापादाया लक्ष्मी उपायुम्मा देवीर्तिष मणिना सह प्रदुर्भूत सुराष्टेसी कीर्तिमृदुर्दा शुक्ति पलामे लक्ष्मी निनाशयामह अगुतिम समृद्धि द्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं च वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीशयतामशः कर्दमेन प्रजाभूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिः

हजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं कुन्तमाहोद्या शोषाणविन्देहं पुरुषानहं यः शुचिः प्रतो भूत्वा द्या च मन्वहं सूक्तं पञ्चलदशथं च शिलिकामसतम् जपेत पद्मूरु पद्म पद्माक्षी पद्मसंभवे कल्मी पद्मची पद्माक्षी ये नसोक्यम लबामे हम अशोदाएँ गोदाएँ धनदाएँ महाधने धनमे लबतां देविं सर्व कामाशदेहि मे पद्म पद्मपत्रे पद्मद पद्मददायताक्षे विश्वप्रिये विश्वमनोनुकूले तत्पादपत्रं मयि सन्निधस्व गोत्रं धनं धान्यं हष्पदं गवेऽर्थं प्रजानां भवसि माताम् आयुष्मन्तं करोतु मे निधनं वायुधनं सूर्योधनं वसु धनमिन्द्रो बृहस्पति वरुणं धनमश्विने सोमं पिब सोमं पिबतु रुत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः दशबुधो न च मात्सर्य न शोभो न शुभामति भवन्तीं कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत सरोज हस्ते सिजलील सरोजहस्ते धवतलाशुकगन्धमाशोभे भगवती हरिवल्ल मनोज्ञे त्रिभुवनमूर्ति प्रसिदम विष्णुपत् क्षमा देवी माधवी माधव प्रिया दी नमावल्लभा विमे विष्णुपत्नी चीमह लक्ष्मी प्रचोदया पं नश्यन्ति मम सर्वदा च स्व आयुष्यमारोग्यमाशु सुमानं महीयते धान्यं धनं पुरुषुम्भपुत्रलावं चतसंवत्सरं दीर्घमायुः एक फोटो काढून मी सगळ्या बसल्या राहत असे